श्रीमद्भगवत गीतायाः पाठारम्भ। ॐ अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नं वदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। व्यासं वसिष्ठनप्तारं सत्ते पौत्रमकल्मषं पराशरात्मजं वन्दे सुखतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मविदये वसिष्ठाय नमो नमः। अचतुर्वदने ब्रह्मा दिवाहुरपरो हरिः आभालोचनः शम्भो भगवान् बादरायणः। प्रथमोऽध्याय सैन्यदर्शनयोगः। श्रीधृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतजुजुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत् सञ्जय। संजय उवाच दृष्ट्वा तु पाण्डवानीकं गुह्यं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत्। पश्येतं पाण्डुपुत्राणामाचार्यमहतिं च मुं बुढां द्रुपदपुत्रेण तव शिष्येण धीमता। अत्र सुरमहेश्वास भीमार्जुन समाजुधि जुजुधान विराटस्य द्रुपदस्य महारथ। दृष्टकेतुश्च कीतान काशीराज्यस्य वीर्यवान् पुरुजित कुन्तीभोजस्य शैवस्य नरपुङ्गवः। युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सुभद्रो द्रौपदेयाश्च सर्व एव महारथाः। अस्माकं तु विशिष्टा जे तन्निबोधतिजोतमा नायका मम संन्यास्य संज्ञार्थं तन् ब्रवीमि ते। भवान् भीष्मस्य कर्णस्य कृपस्य समितिञ्जयः अश्वत्थामा विकर्णस्य समदति जयद्रथः। अन्ये च बहवः शूरा मेधार्थे त्यक्तजीविताः नानाशस्त्र प्रहाराणाः सर्वे युद्धविशारदाः। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं तिदमेतेषां बलं भीमाभिरक्षितं। अयनेषु च सर्वेषु यथा भागमवस्थितः भीष्ममेवाभिरक्ष्यन्तु भवन्तः सर्व एव हि। तस्य संजयन हर्षं कुरु वृद्ध पितामहः
सिंहनादं विनादच्चैः शङ्खं दधौ प्रतापवान् ततः शङ्खार्षभेदश्च पणवान् खगोमुखः सहसैवाभ्यहन्यन्त सशब्दस्तु मूढोऽभवत् ततः शेतैः हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवस्यैव दिव्यो शङ्खौ प्रदधुतः पाञ्चजन्यं हृषीकेशो देवदत्तं धनञ्जय पुण्ड्रुं दधौ महाशङ्खं भीमकर्मा वृकोदरः अनन्त विजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषो मणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकीश्च पराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सुभद्रश्च महाबाहु शङ्खं ददु पृथक् पृथक् सघोषधातराष्ट्राणां हृदयानि वेदारय नवश्च पृथिवीं चैव तुमुलोऽभ्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धातराष्ट्रान् कपिध्वजः प्रभृते शस्त्र संपादे धनुरुद्यम्य पांडवः अर्जुन उवाच ऋषिकेशं तदा वाक्यमिदमाह महीपते सेनयोर्भयोर्मध्ये रथं स्थापयाम्यच्युत यावदेता निरीक्ष्येऽहं जोद्धुकामानवस्थितान् कर्मया सह योद्धव्यमस्मिन् रणसमुद्यमे जुष्यमानानवेक्षेऽहं जयतेऽत्र समागतः धातराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकीर्षवः संजय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोण प्रमुखतः सर्वेषां च महीक्षितान् उवाच पार्थ पश्यतान् समवेतान् कुरुनिति तत्रा पश्यतु स्थितान् पार्थ पितॄनथ पितामहान् आचार्यान् मातुलान् भातॄन् पुत्रान् पौत्रान् सखान् तथा श्वशुरान् श्रुतैश्चैव सेनयोरुभयोरपि तान् समीक्ष्य शकुन्तेय सर्वान् बन्धुरवस्थितान् अर्जुन उवाच रूपया परयाविष्टो विषितन्निदमब्रवीत् दृष्टिमान् सुजवान् कृष्ण जुजुष्टन् समुपस्थितान् सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुं च शरीरं मे रोमहर्षः जायते गाण्डीवं संस्रते हस्तात् तक् चैव परिधायते न च शक्नोम्येव स्थातुं भ्रमतीव च मे मनः
निमितानि च पश्यामि विपरीतानि केशव न तस्यनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नु राज्येन गोविन्द किं भोगैर्जीवितेन वा जे सामर्थ्यकाङ्क्षी तन्नो राज्यं भोगः सुखानि च तैमे बस्तीता युद्धे प्राणं स्वक्ता धनानि च आचार्या पितरः पुत्रा तथैव च पितामहा मातुलः श्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तथा एतान्न हन्तुमिच्छामि घृतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किं नु मयि कृते निहत्य धातराष्ट्रान्न का प्रीतिः स्य जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः तस्मान्नः वयं हन्तुं धातराष्ट्रं स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः साम्य माधव यद्यप्यतेन पश्यन्ति लोभपहत चेतसः कुलक्षया कृतं दोषं मित्रद्रोहे च पातकम् कथं न ज्ञेयमस्माभिः पापदस्मान् निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यभिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मः सनातनः धर्मे नष्ट कुलं कृष्ण मधर्मोऽभिभवत्युत अधर्मभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्तिष्ठु दुष्टा सुवार्षेय जायते वर्णशङ्करः शङ्करो नरकायेव कुलघ्नानं कुलस्य च पतन्ति पितरो येषं लुप्तो पिण्डददक्रियाः दोषैरेतैः कुलघ्नानं वर्णशङ्करकारकैः उच्चाद्यन्ते जातिधर्मः कुलधर्मश्च शाश्वतः उच्चन्न कुलधर्माणं मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रुमा अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज्य सुखलोभेन हन्तुं स्वजनमुद्यतः यदि माम प्रतीकारमशस्त्रं शस्त्रपाणयः धातराष्ट्रारणे हन्युः स्तन्ने क्षेत्र केमतरं भवेत् संजय उवाच एवमुक्त्वार्जुनः संख्ये रथोपस्थौपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः अर्जुन विषादयोगः समाप्त इति श्रीमहाभारते श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे उभय पक्ष सैन्य दर्शने अर्जुन विषाद योग कथने नाम प्रथमोऽध्याय भीमस्यापि रणे भङ्गो मुनेरपि मतिभ्रम
यदि शुद्ध पशुदं वा मम दोष न विद्यते नमो ब्रह्मण देवाय गो ब्रह्मण हिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। ॐ रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीतया पतये नमः। श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।